ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। कारकप्रकरणस्यास्य अस्माकं क्रमे तत्र 20तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 20तमे पाठे तत्र सर्वादौ तावत् अस्माभिः येनाङ्गविकारः इति सूत्रं पठितम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः यत् येनाङ्गेन विकृतेन अङ्गिनः विकारः लक्ष्यते ततः तृतीया स्यात् इति। वस्तुतः विगतपाठे अस्य सूत्रस्य आरम्भः कृतः आसीत्। गतपाठे तत्र सूत्रार्थः उदाहरणं च दृष्टं। तत्र येन अङ्गेन विकृतेन अङ्गिनः विकारः लक्ष्यते ततः तृतीया स्यात् इति सूत्रस्य अस्य अर्थः अस्माभिः दृष्टः। ततः अक्षणाकाणः इत्युक्तम्। अक्षिसम्बन्धिकाणत्वविशिष्टः इति च तत्र अर्थः दृष्टः। अपि च तत्र अङ्गविकारः इति किं नाम अङ्गविकारः इति कुतः उच्यते इति पृष्टं प्रत्युदाहरणोपस्थापनं कुर्वता। अक्षिकाणमस्य नाम यत्र अङ्गम् एव काणं भवति, अङ्गस्य एव काणत्वविवक्षा भवति, तत्र विभक्तिः तत्र तृतीया न भवति। अक्षिकाणम् अस्य प्रथमा एव भवति, अस्य अक्षिकाणम् अस्ति। तदनन्तरम् इत्थं भूतलक्षणे इति सूत्रं पठितम्। तस्य सूत्रस्य अर्थः दृष्टः। कञ्चित् प्रकारं प्राप्तस्य लक्षणे तृतीया स्यात् इति। अर्थः च तत्र दृष्टः। उदाहरणं च दृष्टं। जटाभिस्तापसः, तस्य अर्थः उक्तः। जटाज्ञाप्य तापसत्वविशिष्टः इत्यर्थः इति तत्र उक्तम्। तदनन्तरं तत्र अग्रिमं सूत्रम् अस्माभिः पठितं। संज्ञोऽन्यतरस्यां कर्मणि इति। सूत्रस्य अर्थः दृष्टः। सम्पूर्वस्य ज्ञानातेः कर्मणि तृतीया वा स्यात् इति। पित्रा पितरं वा सञ्जानीते इति तत्र उदाहरणं दृष्टं। कर्मणि तृतीया विभक्तेः एषः तत्र विशिष्टः प्रयोगः कश्चन अस्माभिः दृष्टः। ततः हे तौ इति अग्रे सूत्रम् अस्माभिः पठितम्। सूत्रस्य अर्थः दृष्टः। हेतौ तृतीया स्यात् इति। हेतुः नाम अत्र लौकिकं कारणं, कारणपर्यायः हेतुशब्दः एव अत्र गृह्यते। तत्र कारणं करणम् इत्यनयोः कश्चन भेदो भवति इति सः भेदः मूले एव ग्रन्थकारेण ज्ञापितः। तत्र उक्तं द्रव्यासाधारणं निर्व्यापारसाधारणं च हेतुत्वम् इति। करणत्वं तु क्रियामात्रविषयं व्यापारनियतं च इति उक्तम्।
दण्डेन घटः इति उदाहृतं, पुण्येन दृष्टो हरिः इति च। ततः परं फलम् अपि अत्र हेतुः भवति इत्युक्तं। नाम हेतु इत्यनेन फलमपि गृह्यते। अध्ययनेन वसति इति उदाहरणं तत्र उक्तम्। अध्ययनं तत्र वासस्य फलं भवति। अतः फलरूपं नाम फलमपि हेतुः भवति इति कृत्वा हेतु तादृशफलार्थवाचकात् अध्ययन इति शब्दात् अपि तृतीया विभक्तिः भवति। अध्ययनेन वसति इति पठितं। ततः तत्र सिद्धान्तपरकं वाक्यं किञ्चन अग्रे पठितं। गम्यमानापि क्रिया कारकविभक्तौ प्रयोजिका भवति इति। अर्थात् अवगम्यमानापि अथवा तत्र प्रकरणप्रसङ्गादिवशात् अवगमनं जायते यस्याः अध्याहारबलात् या क्रिया अवगम्यमाना भवति सापि कारकविभक्तौ प्रयोजिका भवति। अतः अलं श्रमेण इत्यत्र श्रमेण इति करणे तृतीया विभक्तिः भवति। तत्र अर्थः उक्तः श्रमेण साध्यन्नास्ति इत्यर्थः इत्येवम् उक्तम्। ततः यः साधनक्रियां प्रति श्रमः करणम् इत्युक्तम्। साधनक्रियां प्रति श्रमः करणं भवति। साधनक्रिया च अत्र गम्यमाना अस्ति, नाम अवगम्यमाना वर्तते। साक्षात् नोक्ता अलं श्रमेण इति साक्षात् नोच्यते। तत्रैव उदाहरणान्तरमपि दृष्टं। शतेन शतेन वत्सान् पाययति पयः इति। तत्र गम्यमाना क्रिया भवति परिच्छिद्य, नाम शतेन परिच्छिद्य, नाम शतेन शतेन विभज्य पृथक्कृत्य इति तत्र विशिष्टः सिद्धान्तः पठितः। ततः वार्तिकं पठितम्। अशिष्टव्यवहारे दाणः प्रयोगे चतुर्थ्यर्थे तृतीया इति। दाणः प्रयोगे तत्र चतुर्थ्यर्थः यदि भवति, चतुर्थर्थः सम्प्रदानम्। अतः तस्मिन् सम्प्रदाने तृतीया विभक्तिः भवति। अशिष्टव्यवहारः यदि गम्यमानः भवति, तत्र उदाहरणं दृष्टं। दास्या संयच्छते कामुकः इति। धर्म्ये तु नाम यत्र अशिष्टव्यवहारो न भवति। अवैदिकः वेदविरुद्धः व्यवहारः अशिष्टव्यवहारः, वैदिकः अथवा वेदसम्मतः व्यवहारः शिष्टव्यवहारः। अतः धर्म्ये तु व्यवहारे तत्र भार्यायै संयच्छति इति उच्यते। सम्यक् इति तत्र प्रत्युदाहृतम्। इति मूले एतावान् विषयः पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। दास्या संयच्छते कामुक इति दास्यै कामुकः प्रयच्छति इत्यर्थः। कामुक इत्यनेन रत्यर्थम् इति गम्यते। दास्यां रतिः धर्मशास्त्रनिषिद्धत्वात् अशिष्टव्यवहार इति भावः। अशिष्टपदप्रयोजनमाह धर्म्येत्विति धर्मादनपेत इत्यर्थः। न तृतीयेति शेषः धर्मपथ्यर्थन्यायादनपेते इति यदिति रत्नाकरः धर्मेत्विति पाठस्तु सुगम एव इति तृतीया विभक्तिः इति एतावत्पर्यन्तम् अस्माभिः तत्र पठितं। सम्यक्। अयं कारकप्रकरणस्य 20तमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् कारकप्रकरणस्यास्य अस्माकं क्रमे 21तमः पाठः आरब्धो भवति। तत्र उच्यते, अग्रे पठनीयं वर्तते। व्याख्याता कथयति किम्? अथ चतुर्थी विभक्तिः। अधुना चतुर्थी विभक्तिः पठ्यते इतः परम् इति। तत्र सूत्रं पठ्यते। कर्मणा यमभि इति व्याख्याता इङ्गितं करोति। मूले पश्यामश्चेत्
कर्मणा यमभिप्रैति स सम्प्रदानम् इति। तत्र कर्मणा कर्मन् इति शब्दस्य तृतीयाविभक्तेः एकवचनान्तम् इदं पदं भवति। कर्मणा यम् यम् इति द्वितीयान्तं भवति यच्छब्दस्य पुंसि। कर्मणा इति कर्मन् इति नपुंसकलिङ्गे विद्यमानस्य तृतीयाविभक्तेः एकवचनान्तम्। अभिप्रैति इदम् अभि प्र इति उपसर्गद्वयपूर्वकस्य इणगतौ इति धातोः निष्पन्नं क्रियापदं भवति। अभिप्र इति उपसर्गद्वयपूर्वकात् इणगतौ इति धातोः लटि प्रथमपुरुषस्य एकवचने इदं क्रियापदं भवति। अभिप्र एति एते धत्यूट्सु इत्यनेन वृद्धिः भवति। अभिप्रैति इति भवति। एवं खलु। उपैति इत्यादिषु पठितं खलु पूर्वं सन्धिप्रपञ्चने। अतः स्मरेयुः सन्धिकार्यम्। इणगतौ इति धातुस्तु विस्तरेण अग्रे अस्माभिः पठिष्यते। सम्यक्। ततः सः सम्प्रदानं सः इति प्रथमान्तं भवति। सः इति तच्छब्दस्य प्रथमाविभक्तेः एकवचनं भवति। सम्प्रदानम् इति प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तमेव भवति। सम्यक्। तत्र सूत्रस्य अर्थः द्रष्टव्यः। तदर्थमत्र किं किम् अनुवर्तते इत्यपि विमर्शः कर्तव्यः। कारके इत्यस्य अधिकारः वर्तते। तत्र व्याख्याता कथयति कर्मसंज्ञकेन गवादिद्रव्येण कर्म किं भवति इति वयं पूर्वं पठितवन्तः स्मः। गवादिद्रव्येण आदिशब्देन तत्र अन्यत् किमपि धनं वा धान्यं वा एतादृशं तत्र द्रष्टुं शक्यं। यम् अभिप्रैति एवं खलु। कोऽर्थः शेषित्वेन अध्यवस्यति एवं खलु। शेषित्वेन अर्थात् भोक्तृत्वेन अध्यवस्यति नाम सम्बन्धयति। तत्र अध्यवसायः इत्यस्य अर्थः यदि अवलोकितः स्यात् तर्हि अत्र इतोपि स्पष्टता भवति। तत्र यद्यपि बहवः अर्थाः सन्ति, यथा उत्साहः इति वा अथवा तत्र कर्मसु दृढयत्नकारकः, अशक्ये बलोद्यमः इति वा, परन्तु प्रकृते तु सम्बन्धयति अथवा सम्बध्नाति इति वक्तव्यं। सम्बन्धं स्थापयति येन सः सम्प्रदानसंज्ञकः भवति इति भावः। शेषित्वेन अध्यवस्यति भोक्तृत्वरूपेण भोक्तृत्वेन येन सः सम्बन्धं कर्तुम् इच्छति तस्य सम्प्रदानसंज्ञा भवति। तदेव कथयति शेषित्वं भोक्तृत्वं नाम शेषित्वं नाम भोक्तृत्वम् इति। शेषित्वेन अध्यवस्यति इति खलु उक्तं। कथयति सम्प्रदीयते यस्मै तत् सम्प्रदानमिति अन्वर्थसंज्ञैषा। इतोपि सरलतया कथयन्नस्ति सम्प्रदीयते अस्मै, यस्य कृते सम्यक्तया दीयते किमपि दानं क्रियते, यस्य कृते सः यः दानं स्वीकरोति, दीयमानं यत्किमपि स्वीकरोति
सः अत्र सम्प्रदानसंज्ञकः भवति, सः सम्प्रदानं भवति इति भावः। एवं खलु? अग्रे उच्यते ततश्च कस्याः क्रियायाः कर्मणा इत्याकाङ्क्षायां दानस्य इति गम्यते। एवं खलु? कस्याः क्रियायाः कर्मणा एवं खलु सम्प्रदीयते इत्यत्र दानक्रिया एव अवगता भवति। तदा दानस्येत्यादिना नाम सम्प्रदानम् इति अनवर्थसंज्ञाबलादेव दानस्य कर्मणा इति अर्थः अत्र लब्धो भवति। एवं खलु? तत्र उच्यते दानस्य कर्मणा यम् अभिप्रैति सः सम्प्रदानसंज्ञः स्यात् इति तत्र उक्तम्। तत्र उच्यते देयद्रव्योद्देश्यं सम्प्रदानम् इति फलितम्। देयद्रव्यस्य उद्देश्यं यद्भवति तत् सम्प्रदानं। यस्मै द्रव्यं क्षन्तव्यं यस्मै द्रव्यं किञ्चन देयं वर्तते, यः स्वीकर्ता वर्तते दानादिकस्य, सः सम्प्रदानं भवति इत्युच्यते। कथयति इति फलितं किम् इति फलितम् कथयति दानस्य अस्तु अग्रे प्रत्युदाहरणचर्चा अस्ति। मूले सूत्रार्थः सकृत् द्रष्टव्यः। दानस्य कर्मणा यमभिप्रैति सः सम्प्रदानसंज्ञः स्यात्। दानस्य कर्मणा येन सः यस्य अभिप्रायं प्रकटयति अथवा येन सः सम्बन्धं स्थापयितुम् इच्छति अथवा यस्य कृते दानं दातुम् इच्छति सः दानस्य स्वीकर्ता सम्प्रदानसंज्ञकः भवति इति भावः। सम्यक् इति सूत्रार्थः। सम्प्रदाने का विभक्तिः भवति इति अग्रे उक्त्वा ततः परमेव उदाहरणं दास्यते। तत्र उदाहरणे एव वयं द्रक्ष्यामः किं सम्प्रदानम् इति। सामान्येन भवतां पूर्वज्ञानं तु अत्र स्यादेव। ततः तत्र अग्रे उच्यते व्याख्यात्र दानस्येति किं दानस्य कर्मणा इत्युक्तं खलु। कथयति पयो नयति देवदत्तस्य। अत्र दानं नास्ति, देवदत्तस्य पयः नयति। पयः अस्ति, देवदत्तः पयम् अधुक्षत् दोहनं कृतवान्, तदनन्तरम् अस्तु विक्रयणाय वा अथवा अन्यस्मै वा दानाय कश्चन अन्यः यज्ञदत्तादिः देवदत्तस्य पयः नयति। कथयति अत्र देवदत्तस्य पयो नयनोद्देश्यत्वे अपि पयनयनं यद्वर्तते तस्य उद्देश्यभूतः देवदत्तः अस्ति, तथापि न सम्प्रदानं। कथयति उद्देश्यत्वेपि न सम्प्रदानत्वं कुतः पयसो दानकर्मत्वाभावात् इति। एवं खलु? पयः यत् वर्तते तद् दानकर्मभूतं नास्ति। एवं खलु? पयः नयति देवदत्तस्य इत्यत्र पयः नयति देवदत्ताय। आम्, अत्र एवमपि भवितुमर्हति। पयः नयति देवदत्तस्य। देवदत्तः पयसः स्वीकर्ता वर्तते, क्रीणाति। अतः तस्य पयः नयति। अत्र पयनयनोद्देश्यत्वं नाम पयनयनोद्देश्यत्वभूतः यद्यपि देवदत्तः वर्तते तथापि तस्य सम्प्रदानत्वं न भवति। कुतः? तत्र दानकर्म नास्ति, पयसः दानं न क्रियते, तस्य कृते दीयते तावदेव। एवं खलु? नाम देवदत्ताय दानं न क्रियते तत्र, परन्तु सः क्रीणाति तत् पयः, अतः तस्य पयः सः वर्तते, तत् पयः तस्य वर्तते, अतः तद् नियमानं वर्तते, तद् नीयते इति उच्यते। एवं खलु इति कश्चन विशेषः अत्र उक्तः। एवमेव रजकाय वस्त्रं ददाति, रजकस्य वस्त्रं ददाति इत्यादिषु अपि उच्यते खलु। तत्रापि एवमेव बोध्यम्।
तत्र रजकस्य वस्त्रं ददाति इति वक्तव्यं। कुतः? वयं तस्य कृते दानं न दद्मः खलु, दत्वा पुनः स्वीकारः अस्ति खलु, वा न वा? अतः तादृशस्थलेषु अपि चतुर्थी विभक्तिः न भवति। सम्बन्धं परिकल्प्य षष्ठी एव तत्र उच्यते, यथा प्रकृते पयो नयति देवदत्तस्य इत्यादिषु यथा तथा। कदाचित् रजकस्य वस्त्रं ददाति इत्यादिषु अग्रे कश्चन विचारः मूले आगतश्चेत् इतोपि विषयः स्फुटीभविष्यति। मया तु किञ्चित् तदुदाहरणमत्र स्मृतम्, अतः किञ्चित् उक्तं, विशेषेण तु अग्रे उत्तरोत्तरं ज्ञायेत। सम्यक्। तदनन्तरम् सम्प्रदानसंज्ञा विधायके प्रथमे अस्मिन् सूत्रे एतावानेव अत्र विशेषो भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। इदं च जानीमः यत् सम्प्रदाने का विभक्तिः भवति इति। तद् अग्रिमसूत्रद्वारा ज्ञाप्यमानं वर्तते ग्रन्थकारेण। सूत्रं वर्तते चतुर्थी सम्प्रदाने इत्यस्ति। तत्र चतुर्थी इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। सम्प्रदाने इति सप्तमी विभक्तेः एकवचनान्तं च पदं भवति। तत्र प्रकृतसूत्रं प्रति अनभिहिते इति अधिकारः लब्धो भवति। सूत्रस्य अर्थः यः सः सरल एव इति कृत्वा तत्र बहु किमपि विशेषतया नोच्यमानं वर्तते। वस्तुतः अर्थः एव नोच्यमानं वर्तते, सूत्रेव सूत्रार्थः सन्निहितः। उदाहरणं दत्त्वा तदनन्तरम् उक्तम् अनभिहिते इत्येव। अनुवर्तत एव इत्यर्थः। अनभिहिते इति अनुवर्तते एव इति तत्पश्चात् वक्ष्यते, परन्तु ततः पूर्वम् उदाहरणचर्चा वर्तते। विप्रायेति इत्युच्यते। तत्र विप्रायगान् ददाति इत्यस्ति। विप्र इति शब्दात् चतुर्थी विभक्तिः अस्ति एषा। तर्हि पश्यन्तु, अत्र दानस्य कर्मणा यम् अभिप्रैति, कम् अभिप्रैति, विप्रम् अभिप्रैति, सः कः, सः विप्रः सम्प्रदानसंज्ञा स्यात्, तस्य सम्प्रदानमिति संज्ञा भवति। सम्प्रदाने चतुर्थी विभक्तिः भवति, एवं खलु। दानक्रियया तत्र कर्म उक्तं कर्म अनुक्तं वर्तते। देवदत्तः ददाति, कर्ता उक्तः वर्तते, कर्म अनुक्तं वर्तते, वा न वा? यदि ददाति, कः ददाति? राजा ददाति अथवा देवदत्तः वा ददाति। सम्प्रदानमपि अनुक्तं वर्तते, केन? क्रियापदेन अथवा क्रियया। अतः कर्ता उक्तः वर्तते, अतः तत्र प्रथमैव न तु तृतीया। सम्प्रदानम् अनुक्तं वर्तते, अतः तत्र चतुर्थी। गौः अनुक्तः वर्तते, अतः तस्य तत्र द्वितीया विभक्तिः च भवति इति। अतः देवदत्तः विप्राय गान् ददाति इति वाक्ये सम्प्रदाने चतुर्थी, सम्प्रदानं च विप्रः, तस्मिंश्च चतुर्थी विभक्तिः अत्र भवति इति भावः। समीचीनं। ततः अग्रे अधुना व्याख्याता इङ्गितं करोति। अनभिहित इत्येव, अनभिहिते एव, अनुक्ते एव इति कथयति। अनुवर्तत एव इत्यर्थः। कुतः इदमुच्यते? नाम अभिहितत्वं यत्र वर्तते तत्र तु, नाम सम्प्रदानस्य अभिहितत्वं यत्र वर्तते तत्र तु चतुर्थी विभक्तिः न भवति। तत्र तु नाम
प्रथमा विभक्तिः एव भवति। कुतः? यतोहि सम्प्रदानं तत्र उक्तं वर्तते। केन उक्तं वर्तते इति चेत् कृता उक्तं वर्तते। कृत् कः तत्र अनीयर् इति वर्तते। तदेव व्याख्याता कथयति दानीयो विप्र इति। मूले पश्यन्तु, दानीयो विप्रः, दीयते अस्मै दानीयो विप्रः इति। एवं खलु, अस्मै दीयते इति कृत्वा अयं विप्रः दानीयः वर्तते इति तत्र उच्यते। व्याख्यात्र कृत्यरुटो बहुलमिति बहुलग्रहणात् सम्प्रदाने अनीयर् इति। यद्यपि भावकर्मणोरेव अनीयर् भवति, यतोहि कृत्सु अपि कृत्यप्रत्ययः एषः वर्तते। तयोरेव कृत्यक्तखलर्थाः इत्युच्यते। अतः भावकर्मणोरेव एते भवन्ति। तथा चेत् तत्र भावकर्मणोरेव भवति इति कृत्वा तत्र सम्प्रदानेन स्यात्, परन्तु सम्प्रदाने अपि भवति। केन? कृत्यरुटो बहुलग्रहणसामर्थ्यात्। क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद् विभाषा क्वचिदन्यदेव विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति इत्युक्तं खलु। असकृत् अस्माभिः बहुलशब्दविषये चर्चा कृता वर्तते। डाचि विवक्षिते बहुलं, द्वे बहुलं इत्यादिषु अग्रेपि बहुत्र बहुलपदार्थः बहुलशब्दः पठनीयः वर्तते। समीचीनं भवतु। तर्हि प्रकृते किं जायते इति चेत् सम्प्रदानार्थे विहितः यः अनीयर्, कस्मात् दा इति धातोः, सः तु सम्प्रदानार्थे विहितः खलु। अर्थात् सम्प्रदानम् उक्तम् अभूत्। केन? अनीयर इत्यनेन उक्तं यदि अभूत् तर्हि तु उक्तत्वात् तत्र चतुर्थी विभक्तिः न भवति। अतः दानीयः विप्रः, दीयते अस्मै इति दानीयः विप्रः इत्येव तत्र उच्यते। अत्र उक्तत्वात् चतुर्थी न भवति। अन्यथा अनभिहिते इति अधिकारसम्बन्धः अत्र यदि न स्यात् तर्हि तत्र प्रकृतेपि चतुर्थी विभक्तिः स्यात्। दानीयाय विप्राय इति किमपि, अथवा दानीयाय विप्रः इति किमपि अनिष्टं रूपं भवति स्म। तन्माभूत् एतदर्थं तत्र एवं खलु, नाम अनभिहिते इत्यस्य अनुवर्तनं भवत्येव। अतः अनुक्ते सम्प्रदाने एव चतुर्थी विभक्तिः भवति इति अस्माभिः बुद्धौ स्थापनीयं। सम्यक्। तदनन्तरम् अग्रिमः विचारः अत्र अस्माभिः द्रष्टव्यः वर्तते। तत्र अग्रे उच्यते ननु, व्याख्यात्र उच्यमानं वर्तते, ननु दानक्रियाकर्मोद्देश्यस्य एव सम्प्रदानत्वे, एवं खलु, दानक्रियाकर्मोद्देश्यस्य एव सम्प्रदानं, दानक्रियारूपं यत् कर्म तदर्थम् उद्देश्यभूतं यद्भवति तस्यैव सम्प्रदानत्वं भवति इति उक्तं खलु। तथा चेत् पच्ये शेते इत्यस्य कश्चन प्रयोगः। पत्ये नाम पत्यर्थं, शेते नाम शयनं करोति इत्यत्र अकर्मकशयनक्रियोद्देश्यस्य पत्युः कथं सम्प्रदानत्वम्? एवं खलु, तस्य पत्युः सम्प्रदानत्वं कथं? कर्मणः सम्प्रदानत्वं तदेव, नाम क्रियया यमभिप्रैति स क्षन्तव्यः, कर्मणा यमभिप्रैति स सम्प्रदानम् इति खलु उक्तम्।
तर्हि प्रकृतिसम्प्रदानत्वं कथं स्यात् इत्याकाङ्क्षायां क्रियाग्रहणमपि कर्तव्यम् इति वार्तिकं। नाम सूत्रे क्रियाग्रहणमपि अपेक्षितं, तदपि कर्तव्यम् इति। एवं खलु? अर्थात् तत्र गतसूत्रे कर्मणः ग्रहणं कृतं, प्रकृतक्रियायाः अपि ग्रहणं कर्तव्यम् इति। क्रियया यमभिप्रैतिसम्प्रदानम् इत्यपि वक्तव्यमिति भावः। तद् कथ्यते अग्रे। तदेतद् अर्थतः सङ्गृह्णाति, नाम एतद् वक्तुम् अर्थपूर्वकम् अत्र सङ्ग्रहणं करोति, अथवा अर्थतः सङ्ग्रहणं कृत्वा प्रकृते सरलीकृत्य वार्तिकं मूले कथयति इति भावः। वार्तिकं भवति एवं, व्याख्याता तत्र इङ्गितं करोति क्रियया यमिति, एवं खलु इत्यस्ति। मूले तावत् तदेव उक्तमेव, क्रियया यमभिप्रैति सोऽपि सम्प्रदानं भवति, तस्यापि सम्प्रदानत्वं भवति। अस्तु, अत्र किम् अग्रे उदाह्रियमाणं वर्तते तदपि अस्माभिः द्रष्टव्यं वर्तते। उदाहरणं श्रुतमेव, तथापि तत्र सङ्गतिं कृत्वा अथवा के विचाराः अग्रे उच्यमानाः सन्ति इति पश्यामः। क्रियोद्देश्यमपि सम्प्रदानमिति यावत् इत्युक्तम्। दानस्य उद्देश्यं, दानोद्देश्यभूतं तु नाम यस्मै दीयते तदपि सम्प्रदानं भवति, परन्तु क्रियोद्देश्यम् अपि सम्प्रदानं भवति। कथयति पत्येषेते इति मूले उदाहृतं खलु, पत्येषेते। तत्र पतिम् उद्दिश्य शेते इत्यर्थः इति अस्य वाक्यस्य अर्थो भवति। नाम पत्युः आह्लादाय वा अथवा पत्या सह शृङ्गारादि प्राप्तुं वा अथवा तस्य सन्तोषाय वा शयनं करोति, तादृशसन्दर्भे इदमुच्यते। कथयति नन्वेदमपि ओदनं पचति इत्यादावपि सम्प्रदानत्वप्रसङ्गः। एवं खलु? न च नाम तत्रापि ओदनाय पचति इति सम्प्रदानत्वप्रसङ्गः स्यात् खलु। कथयति न च कर्मसंज्ञा विधिवैयर्थ्यं शङ्ख्यं। नाम यदि तत्र ओदनम् इत्यस्य सम्प्रदानत्वं स्यात्, क्रियया यमभिप्रैति सम्प्रदानम् इति कथयामः यदि, तर्हि कर्मसंज्ञा व्यर्था खलु स्यात्। अतः आरम्भसामर्थ्यादेव प्रकृते सम्प्रदानत्वं न भवति इति न शङ्कनीयं। यतोहि कर्मसंज्ञायाः वैयर्थ्यं न भवति। कुतः? कथयति अत एव तत्र कर्मत्वसम्प्रदानयोर्विकल्पोपपत्तेः इति चेत् न, नाम अतः तत्र तर्हि किं वक्तव्यं, नाम सम्प्रदानत्वमपि भवति इति कृत्वा विकल्पः भवतु। देवदत्तः ओदनाय पचति, देवदत्तः ओदनं पचति इति उभयथापि भवतु इति चेत् न, तथा न भवति। कुतः? कथयति पत्ये शेते इति अकर्मकस्थले सावकाशायाः सम्प्रदानसंज्ञायाः सकर्मकस्थले कर्मसंज्ञया बाधात् इति। नाम पचति इत्यादौ तु सकर्मकस्थलं वर्तते, एवं खलु। अतः तत्र पत्ये शेते इति अकर्मकस्थलौ अकर्मकस्थले सावकाशा अस्ति का सम्प्रदानसंज्ञा। अकर्मकस्थले तु नैव, अकर्मकस्थले सावकाशः अस्ति, सकर्मकस्थले तु तत्र सम्प्रदानत्वस्य कर्मत्वेन एव बाधो भवति इति प्रतिपाद्यते। यद्यपि मूले अयं विचारः नास्ति, तथापि अस्माभिः अवगन्तुं शक्यः। अग्रे गच्छति तथा च अकर्मकक्रियोद्देश्यमपि सम्प्रदानम् इति फलति इति भावः। अकर्मकक्रिया एव तत्र अपेक्षिता, सकर्मकक्रिया न भवेत् इति अस्ति कश्चन विशेषस्तत्र। समीचीनम्। अधुना तत्र
अग्रे वार्तिकम् अत्र पठनीयं वर्तते। वार्तिकं भवति एवं। कर्मणः करणसंज्ञा सम्प्रदानस्य च क्रमसंज्ञेति व्याख्याता कथयति, इङ्गितं करोति। मूले पश्यन्तु। कर्मणः करणसंज्ञा सम्प्रदानस्य च क्रमसंज्ञा कथयति वार्तिकमिदं, नाम एतद् वार्तिकं वर्तते। कथयति एकस्मिन् वाक्ये कर्मणः सम्प्रदानस्य च समवाये सति इति शेषः। नाम एकस्मिन्नेव वाक्ये यदि कर्म अपि अस्ति सम्प्रदानमपि अस्ति तर्हि तत्र कर्म यद्वर्तते तस्य करणसंज्ञा उच्यते, सम्प्रदानं च यद्वर्तते तस्य कर्मसंज्ञा उच्यते इत्युच्यते। व्याख्याता कथयति यजधातु विषयम् एव इदम् इति अभिप्रेत्य उदाहरति। यजधातु विषयः एव अस्य विधानस्य भवति, अथवा इदं विधानं यजधातु विषयमेव भवति इति। यजधातोः सन्दर्भे एव इदं भवति, अन्येषां धातूनां प्रयोगे सति एषा व्यवस्था नास्ति इति उच्यते। कुतः तथा इति चेत् व्याख्यानपरात् अथवा लक्ष्यमनुरुध्य उदाहरति। किम् उदाहरति? पशुना रुद्रं यजते इति इत्यस्ति। एवं खलु? अत्र तत्र पशुः यः वर्तते सः वस्तुतः कर्म भवति। रुद्रः यः भवति कर्मणः करणसंज्ञा सम्प्रदानस्य च क्रमसंज्ञा इत्युक्तं खलु। रुद्रः अत्र सम्प्रदानम् अस्ति। अतः पशोः करणसंज्ञा भवति, रुद्रस्य च कर्मत्वं, सम्प्रदानभूतस्य रुद्रस्य च कर्मत्वं भवति। कर्मभूतस्य पशोः करणसंज्ञा भवति, सम्प्रदानभूतस्य रुद्रस्य च कर्मसंज्ञा भवति। देवदत्तः पशुना रुद्रं यजते, तत्र देवदत्तादिः इति कर्ता अध्याहार्यः। अतः यजनक्रिया या वर्तते तया देवदत्तः अथवा नाम कर्ता उक्तः, न तु तत्र कर्मरूपः पशुः उक्तः न वा, तत्र सम्प्रदानरूपः रुद्रः तत्र उक्तः वर्तते। अनयोः अनुक्तत्वं वर्तते। अतः पशोः करणत्वं सम्पाद्यते, सम्प्रदानस्य रुद्रस्य च कर्मत्वं सम्पाद्यते एतेन वार्तिकेन। अतः उभयोः अपि अनुक्तत्वात् क्रमशः तृतीया द्वितीया च विभक्तिः भवति इति भावः। करणे तृतीया भवति, अतः पशुना इति उच्यते। सम्प्रदाने नाम कर्मणि द्वितीया विभक्तिः भवति, अतः रुद्रम् इति एवं रीत्या वाक्यप्रयोगः क्रियते इति भावः। समीचीनम्। अग्रे कथयति अत्र यजधातुः दानार्थक इति अभिप्रेत्य आह। यजधातुः अत्र दानार्थकः वर्तते। पशुं रुद्राय ददाति इत्यर्थः। याज्ञिकः अथवा देवदत्तः पशुं रुद्राय ददाति इति दानार्थकः वर्तते। कथयति इदं वार्तिकं छान्दसमेव इति कैयटः, नाम वेदे एव इदं वार्तिकं प्रयुज्यते इति भावः। सम्यक् सम्यक्। इदं तर्हि रुद्रः यः वर्तते तस्य कृते ददाति, दानार्थकः यजधातुः इत्युक्तं खलु। अत्र अयमपि अर्थः कैश्चित् स्वीक्रियते। नाम यागे पशोः समर्पणं क्रियते, नाम छागादेः पशोः कर्तनं कृत्वा तस्य विविधानाम् अङ्गानां
यज्ञाग्नौ क्षेपणं क्रियते अथवा समर्पणं क्रियते, तेन रुद्रः तं पशुं प्राप्नोति इति सायणादिभिः अथवा तदनुसारिभिः तदनुयायिभिः एतादृशः अर्थः अत्र उच्यते। नाम तत्र यागे पशुबलिविधानम् अस्ति इति कथयन्ति। तत्र एतद् वार्तिकमपि प्रमाणत्वेन केचन स्वीकुर्वन्ति। किमुत स्वयं महाभाष्यकारेणापि अत्र पशुबलिपरकं व्याख्यानमेव कृतं वर्तते। नाम यथा रुद्राय पशुः उपाह्रियते, नाम तस्मै दीयते, नाम पशुः यज्ञाग्नौ क्षिप्यते इत्यादिकं भाष्यं यदि पश्यामः वयं तत्रापि वर्तते। तर्हि किमिदं वस्तुतः स एव अर्थः अत्र स्वीक्रियते वा अथवा अन्योपि अर्थः अत्र भवति वा इति चेत् प्रकृते यागे पशुबलिपरकः यः अर्थः वर्तते सः एव स्वीक्रियते। यतोहि भाष्ये इदं वार्तिकं पठितं वर्तते। इदं वार्तिकं यदा लिखितं, यस्मिन् काले लिखितं, तदा एतादृशः व्यवहारः आसीत्, पशुबलिपरकः व्यवहारः आसीत्। यतोहि वार्तिककारस्य भाष्यकारस्य वा तत्र प्रयोगः, तत्र समयः तावानपि प्राचीनः नास्ति यस्मिन् समये तत्र पशूनां मारणं कृत्वा तेषां भक्षणम् अथवा तेषां यज्ञादिषु दानं न क्रियते स्म। अतः भाष्यकारादीनां समये, नाम वार्तिककारादीनां समये इदं सर्वम् आसीत्। एतादृशः प्रयोगाश्च तत्र जनेषु आसन्, अतः तैः एतादृशाः प्रयोगाः दृष्टाः, अतः तान् प्रयोगान् आदाय इदं वार्तिकं रचितं। यतोहि प्रयोगः आदौ, व्याकरणम् अनन्तरं, वा न वा? अस्य अयं तु नार्थः यत् अस्माभिः यज्ञं कृत्वा यज्ञे पशोः समर्पणं, यज्ञे पशोः स्थापनं कर्तव्यम् इति तु अर्थः नास्ति। कुतः? यतोहि तत् कर्म अवैदिकं कर्म भवति। यद्यपि अत्र भवन्तः श्रोतारः विप्रतिपद्येरन्, अपि च भारतवर्षे ते सम्प्रदायाः अपि विप्रतिपद्येरन्, विप्रतिपत्तिम् उपस्थापयेरन्, ये एतत् कर्म वैदिकं कर्म इति कथयन्ति। उदाहरणाय शङ्कराचार्यसम्प्रदाये स्वयं शङ्कराचार्यः, तस्य शिष्याः मीमांसकाः अथवा अन्ये वा, वर्तमाने अपि छागादिपशोः स्वयं हननं कृत्वा यागे क्षिपन्ति, नाम तेन यागं कुर्वन्ति। कथयन्ति च पशुना स्वर्गकामः पशुना यजेत, नाम यदि पशुना यज्ञं कुर्वन्ति तर्हि स्वर्गः लभ्यते इति कथयन्ति। परन्तु तथा नास्ति। अन्ये सम्प्रदायिनः ये सन्ति ते अत्र विरोधं कथयन्ति। वस्तुतः एतादृशी अवधारणा जैमिनेः मीमांसाशास्त्रादुत्पन्ना इति केचन कथयन्ति, प्रतिपादयन्ति। परन्तु जैमिनीसूत्राणामेव व्याख्याभेदेन, नाम तथा तत्र व्याख्या नास्ति, तथा तत्र विवक्षा नास्ति, वेदविरुद्धम् इदं कर्म भवति, इदं न कर्तव्यम् इति प्रकारान्तरेण प्रतिपादयन्ति। उदाहरणाय तत्र आर्यसमाजसंस्थायाः संस्थापकः स्वामी दयानन्दमहोदयः, तस्य अनुयायिनः युधिष्ठिरमीमांसकादयश्च, ते तु एतत् सर्वं नाङ्गीकुर्वन्ति, न च तथा प्रतिपादयन्ति। दृढैः प्रमाणैश्च वेदे इदं सर्वं नास्ति इति कथयन्ति। अस्मिन् विषये अस्माभिः विशेषेण इतोपि विस्तरेण च इतोपि चर्चा तत्र कारकप्रकरणे
अग्रे करिष्यते। प्रेष्य भ्रुवोर्हविषो देवता सम्प्रदाने इति सूत्रपठनवेलायां करिष्यते। तत्र छागस्य वपायाः मेधसः अनुब्रूहि, छागस्य वपायाः मेधसः प्रेष्य इत्यादीनाम् उदाहरणानां सन्दर्भे इतोपि विस्तरेण अग्रे चर्चा करिष्यते। केचन अत्र एवमपि अर्थं स्वीकुर्वन्ति, पशुः कः, पशुं रुद्राय ददाति अथवा पशुना रुद्रं यजते इत्यत्र पशुः कः? अत्र पशुः ज्ञानरहितः, येन ज्ञानार्जनं न कृतं, यस्य सविधे ज्ञानं नास्ति सः पशुरेव खलु। सामान्यज्ञानं तु सर्वस्य भवति। बुभुक्षा अस्ति, अधुना खादनीयं, अग्रे जलम् अस्ति, अत्र न प्रवेष्टव्यं, कामबाधः अस्ति, अतः मैथुनादिक्रिया कर्तव्या, एतादृशं ज्ञानं तु पशुषु अपि भवति। परन्तु विशिष्टं धार्मिकं ज्ञानं यस्मिन् नास्ति सः पशुः, एवं खलु। तं पशुं रुद्राय ददाति। रुद्रः कः? गुरुकुलाधीशः, कश्चन आचार्यः, तपस्वी, यस्य कर्म वेदविद्यानां संरक्षणं भवति, सः, अतः तस्य कृते स्वकीयं पशुम् एषः यजमानः ददाति। भोः, मम एतं पशुं स्वीकरोतु, एतम् उत्तमं करोतु, ज्ञानवान् एषः भवतु, अस्मिन् विद्यमानं पशुत्वम् अपगच्छतु, धार्मिकं ज्ञानम् अस्मिन् सङ्क्रान्तं भवतु इति तत्र उच्यते। सम्यक्। कथयति नाम इति एवं रीत्या कैश्चित् अत्र व्याख्याभेदेनापि समन्वयनं क्रियते। परन्तु अस्माभिस्तु स्वस्य हृदयस्य शब्दं श्रुत्वा किं न्याय्यं किम् अन्याय्यं, किम् एकस्य छागस्य कर्तनं कृत्वा यज्ञकुण्डाग्नौ तस्य समर्पणं, तावतीं महतीं हिंसां कृत्वा जीवपीडां प्रदाय ततः अस्माकं स्वर्गः लभ्येत वा इति चिन्तनस्य कश्चन विषयः वर्तते। आम्, येषां मते अत्र लभ्यते, स्वर्गः लभ्यते, सत्यं लभ्यते, पशुः अपि स्वर्गं प्राप्नोति, अस्माभिरपि स्वर्गः प्राप्यते इति ये मन्वानाः, ये अत्र विश्वसन्ति, यैः अत्र उपविश्यैव सः स्वर्गः दृष्टः वर्तते, तेषां मते अस्ति। अस्मदादयः केचन ये नाङ्गीकुर्वन्ति, न, तेषां मते तन्नास्ति। अतएव स्वयं जैमिनेः अपि गुरुः महाभारते कथयति महर्षि वेदव्यासः किं, यत् बीजैः यष्टुमर्हत, बीजैः यष्टव्यं न छागं हन्तुमर्हत इति महाभारते सः उपदिशति। नाम तादृशानि बीजानि, पुरातनानि बीजानि, येषु अङ्कुरणोत्पत्ति क्षमता नास्ति, तादृशैः बीजैः, बीजानि वा तण्डुलबीजानि वा, तादृशैः बीजैः यष्टव्यं, यागः कर्तव्यः। तत्रापि पश्यन्तु महर्षि वेदव्यासस्य अवधारणा, नाम तत्र जीवः न स्यात्, एवं खलु। छागं नो हन्तुमर्हत, न, छागस्य हननं कर्तुं भवन्तः नैव शक्नुवन्ति इति तत्र निषेधः कृतः वर्तते। नाम एतादृशपाखण्डाचारः वेदविरुद्धः वर्तते, सः नाचरणीयः इति स्वयं महर्षि वेदव्यासः महाभारते कथयति। तत् प्रमाणसहितम् अहम् अग्रे प्रेष्यभ्रुवोर्हविषो देवता सम्प्रदाने इति सूत्रपठनवेलायां कथयिष्यामि। यद्यपि एतावान् विस्तृतः विषयः अत्रत्यः नास्ति, तथापि किञ्चित् सूक्ष्मतया सरलतया च विषयः भवतां पुरतः अत्र उपस्थापितः। यतोहि
वयं यदा अधीत्य समाजोन्मुखाः भवामः तदा समाजे बहुविधाः जनाः एतादृशान् विषयान् आदाय अस्माकं मार्गदर्शनं पृच्छन्ति, एवं खलु? अस्माकं सकाशात् मार्गदर्शनम् इच्छन्ति च। तदा तेषां मार्गदर्शनाय अस्माकं सविधे एतादृशं विश्लेषणात्मकं ज्ञानमपि स्यात्, अथवा यानि उदाहरणानि उक्तानि तेषाम् उदाहरणानां समन्वयनप्रकारः अपि तत्र स्यात्। अतः पतञ्जलिना अपि तत्र पशुबलिपर्का व्याख्या महाभाष्ये कृता। तत्रापि इत्थमेव समन्वयनं किं तस्य काले तस्मिन् समये अयं सर्वोपि वेदविरुद्धः आचारः, नाम अस्माकं वेदविरुद्धः अन्येषां मते वेदसम्मतः एव आरब्धः आसीत्। अतः यथा यथा तेन तेषु प्रयोगाः दृष्टाः अथवा वार्तिककारेण वा तथा तथा व्याकरणं रचितं। व्याकरणस्य कार्यं तु व्यवहृतस्य शब्दस्य अन्वाख्यानं वर्तते। व्याकरणम् उपदेशं न करोति, आम् यद् भवान् छागं कर्तयतु स्थापयतु अग्नौ, न। तत्तु कर्म वैदिकम् अवैदिकं वा इत्येतदर्थं वेदः ज्ञेयः, एवं खलु? तदर्थञ्च इतोपि अग्रे अस्माभिः वेदाङ्गानि सर्वाणि निरुक्तनिघण्ट्वादिकम् एतत् सर्वम्, अपि च वेदव्याख्यानपराः ग्रन्थाः ये अन्ये इतिहासपुराणादयः, ब्राह्मण आरण्यकादयः, तेषु वर्णितं, तेषु कृतं वर्णनम्, अपि च वेदे उक्तः विषयः, तयोः यदि विरोधः अस्ति तर्हि वेदेतरग्रन्थेषु वेदविरुद्धस्थलानि त्याज्यानि, वेदसमर्थनस्थलानि एव ग्राह्याणि इति अपि कश्चन विवेकः अपेक्षितः भवति वेदार्थनिर्णयाय भवतु। अयं विषयः अतीव विवादास्पदः वर्तते। नाम पशुबलेः समर्थकाः तु नैव एतद् वैदिकमेव इत्येव प्रतिपादयन्ति, परन्तु अस्माकं मते तु ते वराकाः तावदेव, अन्यत् किमपि न। स्वामी दयानन्दमहोदयः सत्यार्थप्रकाशे कथयति, यदि छागस्य हननेन तव स्वर्गः छागस्य वा स्वर्गः लभ्यते स्म अथवा लभ्यते इति, तर्हि विलम्बः कुतः? त्वं स्वयमेव छागम् अपाकृत्य स्वयमेव यज्ञाग्नौ कूर्दनं कुरु, स्वर्गः लप्स्यते। तावद्धैर्यं यदि नास्ति तर्हि मूके निर्दुष्टे सरले प्राणिनि च हिंसात्याचारं कर्तुमपि तव यः कोऽपि अधिकारः नास्ति इति डिण्डमघोषपूर्वकं स्वामी दयानन्दः तदीये सत्यार्थप्रकाशः इत्याख्ये ग्रन्थे कथयति। भवतु, अयं विषयः अग्रे इतोपि अस्माभिः विस्तरेण चर्चनीयः वर्तते। मया उक्तमेव प्रेष्यगुरोर्ह विशो देवता सम्प्रदाने इत्यत्र, तत्रैव वयं द्रक्ष्यामः। अपि च एतेन अहं ये तु नूतनाः सन्ति अध्येतारः अत्र ग्रन्थस्यास्य, तेभ्यः एतमपि सन्देशं दातुम् इच्छामि। युक्त्या विचार्य सर्वं सम्यक् अधीत्य एव अस्माभिः ग्राह्यं यत् तत्त्वम् अस्ति तद् ग्राह्यं, तस्य एव ग्रहणं कर्तव्यम्। अस्तु, अग्रे इदानीम् अस्मिन् एतद्वार्तिकगतः विशेषः सम्पन्नः। इदानीम् अग्रे अत्र सूत्रं वर्तते, सूत्रं पठनीयं वर्तते। सूत्रं वर्तते तत्र सम्प्रदानसंज्ञां विधायकमेव सूत्रान्तरं वर्तते। वस्तुतः रुच्यर्थानां प्रीयमाणः इति तत्र रुच्यर्थानाम् इति षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः बहुवचनान्तं भवति। रुचिः अर्थः येषां ते रुच्यर्थाः, तेषां रुच्यर्थानां धातवः विवक्षिताः। अत्र प्रीयमाणः, तत्र प्रथमाविभक्तेः एकवचनान्तं पदं भवति प्रीयमाणः इति। कारके
इति अधिकारः अत्र लभ्यते। कर्मणा यमभिप्रैति सम्प्रदानम् इत्यतः सम्प्रदानम् इति च लभ्यते। रुच्यर्थानां धातूनामिति मूले सूत्रार्थः सकृत् पठनीयः। किमुक्तं? रुच्यर्थानां धातूनां प्रयोगे प्रीयमाणः अर्थः सम्प्रदानं स्यात् इति इत्युक्तम्। व्याख्याता कथयति रुचदीप्तौ अभिप्रीतौ च इति अग्रे पठिष्यते, तिङन्तेषु पठिष्यते धातुः अयं, तिङन्तप्रकरणे पठिष्यते। रुचदीप्तौ अभिप्रीतौ च कथयति दीप्तिरिह न रुच्यर्थः प्रीयमाण इति विरोधात्। तथा च प्रीतिजननार्थानाम् इत्यर्थः। नाम अभिप्रीतिः नाम रुचिविशेषः अभिप्रीत्यर्थकः एव रुचधातुः अत्र स्वीक्रियते, दीप्त्यर्थकः रुचधातुः अत्र न स्वीक्रियते, यतोहि धातोः अर्थद्वयम् अस्ति इति भावः। किमुक्तं? तथा च प्रीतिजननार्थानाम् इत्यर्थः। रुच्यर्थानाम् इत्यस्य कोऽर्थः? प्रीतिजननार्थानाम् इति अर्थः। प्रीतिजननार्थाः ये सन्ति धातवः रुचि इत्यादयः, तेषाम् अत्र ग्रहणं क्रियते। नाम ते अत्र रुच्यर्थानाम् इत्यनेन पदेन अवगन्तव्याः। प्रीयमाणः कथयति समवायेन प्रीत्याश्रयः इत्यर्थः इति। नाम प्रीतेः आश्रयः यः वर्तते समवायसम्बन्धं पुरस्कृत्य सः अत्र प्रीयमाणः भवति इति। प्रीतेः आश्रयः अर्थात् प्रसन्नतां प्राप्नोति यः जनः सः जनविशेषः सः। तत्र प्रीत्याश्रयं विहाय वाक्ये अन्यस्य यस्य श्रवणं भविष्यति तत्कर्तृका रुचिः भवति। तद् उदाहरणे अस्माभिः पठिष्यते। उदाह्रियते अग्रे किं हरये रोचते भक्तिः इति इत्यस्ति। तर्हि अत्र रुच्यर्थकः धातुः वर्तते रोचते। तत्र प्रीयमाणः वर्तते हरिः, सः सम्प्रदानम् अस्ति, अतः चतुर्थी भवति। चतुर्थी सम्प्रदाने कर्तृत्वं भजते भक्तिः, भक्तिः हरये रोचते, भक्तिः कर्तृरूपा वर्तते। सम्यक् व्याख्याता कथयति भक्तिः स्वविषयां प्रीतिं हरौ जनयति इत्यर्थः इति। भक्तिः या वर्तते सा भक्तिः स्वविषयां प्रीतिं नाम तस्याः भक्तेः यः विषयः भवति प्रीतिः, प्रीतिः नाम तृप्तिविशेषः तर्पणम् एवं खलु। प्रीतिं हरौ जनयति इति वाक्यस्य अर्थः भवति। कस्य? हरये रोचते भक्तिः इत्यस्य। भक्तिः हरये रोचते कथयति भक्तिगतव्यापारप्रयोज्यप्रीत्याश्रयत्वात् हरेः कर्मत्वं प्राप्तं। हरेः अत्र कर्मत्वं प्राप्तं भवति यतोहि प्रीत्याश्रयत्वं हरेः वर्तते इति। तदपवादोऽयं नाम कर्मत्वं प्रबाध्य प्रकृते सम्प्रदानत्वं विधीयते। चतुर्थी क्षन्तव्यः रुच्यर्थानां प्रीयमाणः इत्यनेन एवं खलु इति कश्चन विशेषः अत्र वर्तते। इदानीम् अग्रे इतोपि अत्र सन्ति विचाराः। नाम तत्र भक्तिः कर्तृत्वं कथं प्राप्नोति इत्येतस्मिन् विषये काचित् चर्चा अत्र करिष्यते। तदर्थं केचन सिद्धान्ताः सरलतया अग्रे वक्ष्यन्ते। तान् सिद्धान्तान् पुरस्कृत्य वयम् अग्रिमपाठे इतोपि एतत् सूत्रविषये विस्तरेण पठिष्यामः। अधुना तावत् अत्रैव वयं सूत्रस्य अस्य उपसंहरणं
पाठस्यास्य उपसंहरणं कुर्मः, मङ्गलं च कुर्मः। आम्, मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 21तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।